दुर्गा पुष्पाञ्जलि स्तोत्रम्। भगवति भगवत्पदपङ्कजं भ्रमरभूतसुरासुरसेवितं सुजनमानसंहसपरिस्तुतं कमलया मलया निभृतं भजे। ते उभे अभिवन्देऽहं विघ्नेशकुलदैवते नरनागाननस्त्वेको नरसिंहं नमोऽस्तु ते। हरिगुरुपदपद्मं शुद्धपद्मेनुरागात् विगतपरमभागे सन्निधायादरेण तदनुचरि करोमि प्रीतये भक्तिभाजां भगवति पदपद्मे पद्यपुष्पाञ्जलिं ते। केनैते रचिताः कुतो नु निहिताः शुम्भादयो दुर्मदाः केनैते तव पालिता इति तत् प्रश्ने किमचाक्ष्महे। ब्रह्माद्या अपि शङ्किताः स्वविषये यस्याः प्रसादावधि प्रीता सा महिषासुरप्रमथिनी छिन्दादवद्यानि मे। पातु श्रीस्तु चतुर्भुजा किमु चतुर्बाहोर् महाजन्भुजान् दत्तेष्टादशदा हि कारणगुणाः कार्ये गुणारम्भकाः सत्यं दिक्प्रतितन्दन्ति सङ्ख्यभुजमृत्युभुः स्वयंभुः स्वयं धामैकप्रतिपत्तये किमथवा पातुं दशाष्टौ दिशः प्रीत्याष्टादश संहितेषु युगपद्यवीपेषु दातुम्बरान् त्रातुं वा भयतो बिभर्षि भगवत्यष्टादशैतान् भुजान् यद्वाष्टादशदा भुजांस्तु विवृतः काली सरस्वत्युभे मीलित्वैकमिहानयोः प्रतयितुं सा त्वं रमे रक्ष मां। स्तुतिमितस्तिमितः सुषुमादिना नियमतोऽयमतोऽनुदिनं पठेत् परमया रमयामि निषेव्यते परिजनो रिजनोऽपि च तं भजेत्। रमयति किल कर्षस्तेषु चित्तं नरानम वरजवर यस्माद् रामकृष्णः कवीनाम् अकृतसुकृतिगम्यं रम्यपद्येकहर्म्यं स्तवनमवनहेतुं प्रीतये विश्वमातुः। इन्दुरम्यो मुहुर्बिन्दुरम्यो यतः सानवद्यं स्मृतः श्रीपतेः सूनूना कारितो योधुना विश्वमातुः पदे पद्यपुष्पाञ्जलिः।